भक्तजनों, शनिवार के दिन जो भी भक्त सूर्य पुत्र भगवान शनि देव की पूजा पाठ करता है और पूजा पाठ के वक्त इनके मंत्रों का जाप या श्रवण करता है, तो उस भक्त का जीवन चाहे कितना भी खराब क्यों ना चल रहा हो, चाहे फिर उसकी 7.5 ही क्यों ना चल रही हो, या फिर शनि की ढैया चल रही हो, तो ऐसे समय में भी वह व्यक्ति शनि देव की कुदृष्टि से बचा रहता है। भक्तजनों, इन मंत्रों के प्रभाव से शनि देव जी उस व्यक्ति की कुंडली में दोष के प्रभाव को कम कर देते हैं। भक्तजनों, ऐसा देखा गया है कि जिस व्यक्ति की कुंडली में 7.5 या ढैया चल रही हो, तो वह व्यक्ति चारों ओर से अनेक समस्याओं से घिर जाता है। ऐसे व्यक्ति की आर्थिक स्थिति बहुत कमजोर होने लगती है। वो जहाँ कहीं भी किसी भी काम में हाथ डालता है तो वहीं से ही उसको निराशा हाथ लगती है और धीरे धीरे वह व्यक्ति शनि देव की कुदृष्टि का शिकार होता चला जाता है। उसको भयंकर बीमारी जकड़ लेती है और उस बीमारी के इलाज में होने वाला खर्च भी उसकी क्षमता से बाहर होता चला जाता है। उसके पास दवा लेने का भी पैसा नहीं बचता। भक्तजनों, शनि की 7.5 में और शनि की ढैया में दो बातें विशेष रूप से देखी गई है। पहली तो ये है कि जिस व्यक्ति के ऊपर 7.5 या शनि की ढैया का चरण चल रहा होता है, तो उस वक्त उस व्यक्ति की कोई भी सहायता नहीं करता, चाहे फिर उसका कोई कितना भी खास ही क्यों ना हो। ऐसी स्थिति में उस व्यक्ति का कोई भी साथ नहीं देता, बल्कि जो लोग उस पर विश्वास करते थे वो भी उसको शक की निगाहों से देखते हैं। और दूसरी बात ये है, किसी व्यक्ति द्वारा उधार पैसा मांगने पर जब भी ऐसा कोई व्यक्ति जिसकी 7.5 या ढैया चल रही हो, तो वो अगर उस व्यक्ति को अपना पैसा उधार दे देता है, तो उसका उधार दिया पैसा जल्द वापस नहीं आता या उसे वो पैसा कभी प्राप्त नहीं होता। उधार लेने वाला व्यक्ति उसको धोखा अवश्य ही देता है। तो भक्तजनों, ऐसी ही अनेकों समस्याओं से छुटकारा पाने के लिए और आपके साथ कभी भी कोई धोखा ना हो, उसके लिए भक्तजनों आज हम आपके लिए एक खास मंत्र लेकर आए हैं, जिसको अगर आप नियमित रूप से श्रवण कर लेते हैं और इस मंत्र को अपनी दिनचर्या में लेते हैं, तो आपकी सभी समस्या पहले ही दिन से कम होने लगती है। शनिदेव का आशीर्वाद आपको प्राप्त होने लगता है और सभी मुसीबतों से छुटकारा मिल जाता है। तो आइए भक्तजनों, ज्यादा देरी ना करते हुए पूरी श्रद्धा व विश्वास के साथ शनि देव के इस मंत्र का जाप कर लेते हैं। लेकिन उससे पहले आप सभी भक्तजनों से एक छोटा सा निवेदन है कि अगर आपको हमारा ये वीडियो पसंद आया हो तो वीडियो को लाइक व शेयर जरूर करिएगा और हमारे चैनल दैविक मंत्र को सब्सक्राइब कर बेल की घंटी को ऑल पर क्लिक कर लीजिएगा, क्योंकि भक्तजनों बहुत से भक्त चैनल तो सब्सक्राइब कर लेते हैं पर बेल वाली घंटी को ऑल पर क्लिक नहीं करते, जिससे वह वीडियो उन तक पहुंच ही नहीं पाता है। तो आप सभी भक्तों से निवेदन है कि सब्सक्राइब करने के तुरंत बाद बेल वाली घंटी पर क्लिक कर ऑन कर लीजिए, ताकि आने वाले अन्य वीडियो आप तक सबसे पहले पहुंचे। और कमेंट्स बॉक्स में शनिदेव जी के लिए एक प्यारा सा कमेंट लिखकर अपनी उपस्थिति जरूर दिखाएं। शनिदेव जी आपका कल्याण अवश्य ही करेंगे। तो आइए भक्तजनों मंत्र का श्रवण कर लेते हैं। नीलांजन समाभासं रविपुत्रं यमाग्रजं छायामात्रण्डसम्भूतं तं नमामि शनैश्चरम्। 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 नीलाञ्जनसमाभासं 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 रविपुत्रं यमाग्रजं छायामात्रण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जनसमाभासं। रविपुत्रं यमाग्रजं छायामात्रण्डसम्भूतं तं नमामि शनेश्चरम्। नीलाञ्जनसमाभासं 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 रविपुत्रं यमाग्रजं छायामात्रण्डसम्भूतं तं नमामि शनैश्चरम्। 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 नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं। छायामात्रण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं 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 छायामात्रण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जनसमाभासं। रविपुत्रं यमाग्रजं छायामात्रण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जनसमाभासं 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 रविपुत्रं यमाग्रजं छायामात्रण्डसम्भूतं तं नमामि शनैश्चरम्।